धान्यं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः तदेव लग्नं सदनं तदेव धाराफलं चन्द्रफलं तदेव विद्याफलं दैवफलं तदेव लक्ष्मीपदे कैङ्कर्येश्वरामेन्द्र योगेश्वर कृष्णो यत्र दातोधनुन्दर तत्र दाभिजयो भूति धृपाने जन्म जन्मम सकलकल्याणं या देवी सर्वमङ्गला संस्मरदा पुरुषो सर्वदा जयमङ्गलं लाभस्तेषां जयस्तेषां कृतस्तेषां पराभव एतेषां प्रतिहस्तो जनार्दन आपदत्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके योनित्यमच्युतैकां युग्मरुक्मां व्यामोहरसतिधराणि त्रिमेनमेन अस्मदो भगवते सदैकसिन्धु रामानुजस्य शरणं शरणं प्रपद्ये मातापितैवतर विभूति केशवाय स्वाहा नारायणाय स्वाहा माधवाय स्वाहा शैवविक्रम गोविन्दाय नमः विष्णवे नमः मधुसूदनाय नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः सङ्कर्षणाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः अनिरुद्धाय नमः पुरुषोत्तमाय नमः योगक्षाय नमः नारसिंहाय नमः अच्युताय नमः जनार्दनाय नमः उपेन्द्राय नमः हरये नमः हर श्रीकृष्ण परब्रह्मणे नमः। ఉత్తిష్టభూతవిశాజానం ఏదేమి భూమిభారకం ఏషేమి బ్రహ్మగత్వ సమారభిన ముక్కు పుచ్చుకుని ప్రాణాయామం చేయండి. ఆం ప్రాణానాయమ్య ముక్కు పుచ్చుకుని ప్రాణానాయమ్య ఓం భూ ఓం భువః ఓం సువః ఓం మహః ఓం జనః ఓం తపః ఓం సత్యం హం తత్సవితుర్వరేణ్యం భర్గో దేవస్య ధీమహి ధియో యో నః ప్రచోదయాత్. ఆపో జ్యోతిరసామృతాం తదంగేన శ్రీమన్మహాదేవాయ నమః. గుర్తు పెట్టాను శ్రీమన్మహాదేవాయ నమః. వృక్షం దోసాగరా సప్త దీపావసంధనా ఋగ్వేద యజుర్వేద సామవేదోపర్మణాదేవతాదిం సమస్తుతా శ్రీమన్మహాకలశదేవతాభ్యం నమః. అక్షరం పాంత ఐశ్వర్యమస్సు పుష్పాని పాదాసుందర కావేరీం జలసన్నిధం కురు. ఆం పుండరీకాక్షాయం నమః. పుండరీకాక్షాయం హిరణ్మయం భూతబ్రహ్మ హునీమహే ఇంద్రస్సునీతం. మనసులో స్వామి గణపతి నమస్కారం చేస్తున్నామ్మా. అం గణానాం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పదః ఆవిష్విన్విన్వదపింసిదా సాధనం శ్రీమన్మహ గణాధిపతయే నమః. ధ్యాయామి ధ్యానం సమర్పయామి ఆవాహయామి ఆసనార్థేన అక్షతాం సమర్పయామి వాద్యోవాద్యం సమర్పయామి అస్తహో అర్ఘ్యం సమర్పయామి ముఖే మూడుసార్లు ముఖే ఆచమనీయం సమర్పయామి అనంతరేణ శుద్ధాచనీయం సమర్పయామి శ్రీమన్మహ వరచూర్ణం సమర్పయామి పుష్పం ఓం సుముఖాయ నమః ఓం ఏకదంతాయ నమః ఓం కపిలాయ నమః ఓం గజకర్ణికాయ నమః ఓం లంబోదరాయ నమః ఓం వికటాయ నమః ఓం విఘ్నరాజాయ నమః ఓం ధూమకేతవే నమః ఓం జనాదక్షాయ నమః ఓం బాలచంద్రాయ నమః ఓం ఆగ్రేయ సర్వదేవానాం ధూమోయాం ధూపమాగ్రాపయామి ప్రత్యక్ష దైవం దర్శయామి రూపదైవాంతరే ముఖే శుద్ధాదనీయం సమర్పయామి శ్రీమన్మహ గణాధిపతిదేవతాభ్యం నమః. నైవేద్యానేన ఫలం నివేదయామి నైవేద్యేన ఫలం నివేదయామి. ఓం భూవస్వరేణ్యం భర్గో దేవస్య ధీమహి ధియో యో నః ప్రచోదయాత్. చూపించారు. ఓం ప్రాణాయ స్వాహ వానాయ స్వాహ దానాయ స్వాహ వాన్యాయ స్వాహ సమానాయ స్వాహ మధ్యే మధ్యే పానీయం సమర్పయామి వాద్యో వాద్యం సమర్పయామి అస్తః అర్ఘ్యం సమర్పయామి ముఖే ఆచమనీయం సమర్పయామి అనంతరే శుద్ధాచనీయం సమర్పయామి శ్రీమన్మహాగౌరీ గణాధిపతిదేవతాభ్యం నమః. నమః దక్షిణా పంచతాంబూలం సమర్పయామి తాంబూలకామేన అక్షరాం సమర్పయామి. అతః. मन्त्रनीराधनं दर्शयामि। अघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यो सर्वसर्वेभ्यो नमस्ते अस्तु भगवन् विश्वेश्वराय त्रयम्बकाय भ्रान्तकाराय कालाग्नि कालाय कालाग्रुद्धाय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्मः देवाय नमः। श्रीमन्महागणाधिपतये नमः। मङ्गलनीराधनं दर्शयामि। जय भगवान् गणेशपदभ्यं नमः। सुप्रीतो सुप्रसन्न वदनो भवतु तदङ्घेन श्रीमन्महागणाधिपदेवतभ्यं नमः। जगत्स्थानं प्रवेश शनिभ्यश्च राहवे केतवे नमो नमः। नवग्रह आदित्याद्रवग्रहादेवताभ्यं नमः। अधिदेवता वत्सादिदेवता सहित आदित्याद्रवग्रहादेवताभ्यं नमः। ध्यायामि नमस्कारं చేసుకోండి। ध्यायामि ध्यानं समर्पयामि। आवाहयामि आसनावधेन अक्षतां समर्पयामि। సన్నిహిత పైన ప్రోక్షి पाठ्यवाद्यं समर्पयामि। स्ववर्यं समर्पयामि। मुखे आचमनीयं समर्पयामि। अनन्तरेण शुद्धाचनीयं समर्पयामि। वस्त्राणि दिव्यचन्दनादिं समर्पयामि। हरिद्वरचूर्णं कुङ्कुमाभिलेपन पुष्पाणि पोषायां समर्पयामि। सर्व आदित्याद्रवग्रहादेवताभ्यं नमः। अधिदेवता वर्त्यादिदेवता सहिता आदित्याद्रवग्रहा भूर्वस्वरेण्यं भगवा देवश्रीमहेभ्यो यो नः प्रचोदयात्। भ्यो यो नः प्रचोदयात्। गुरु साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। तं तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। हरि ओं दक्षं योरारुणीमहे घातं यज्ञाय घातं यज्ञपतये दैवे सस्यरस्सनः सस्यरमानसेभ्यः ऊर्ध्वं जिगात भेषजं तन्नो अस्सं द्रुपदेशं चतुष्पदे। ॐ शान्तिः शान्तिः शान्तिः। ॐ केशवाय नमः। ॐ गोविन्दाय नमः। ॐ विष्णवे नमः। मधुसूदनाय नमः। त्रिविक्रमाय नमः। वामनाय नमः। श्रीधराय नमः। ऋषिकेशाय नमः। पद्मनाभाय नमः। दामोदराय नमः। हरये नमः। हर श्रीकृष्ण परब्रह्मणे नमः। श्री ब्रह्म विष्णु शिवात्मकाय श्री साक्षात् गुरवे नमः। सवर्ण सहस्रदीन पुरुषः सहस्राक्ष सहस्रमान् सहोमि विश्वरूपान् अत्यधिष्ठदशाङ्गनं पुरुषमेवेदं सर्वं यद्भूतं यच्च भव्यं उदामृतत्वशेषाः रथन्येनातिरोहति एतावानस्य महिमा अतो जागच्च पुरुषः पादो विश्वाभूतानि त्रिपादश्यामलं दिवे त्रिपादोद्भा उदय पुरुषः पादो सेवा भवात्मनः ततो विश्वग्निक्रामद् शासनानशने अभि तस्मात् सीधाज्यं ग्रीष्मविद्मशरद्भविः सप्ताश्यासत्परितयः त्रिसप्तसमिधकृताः देवाय गण्डन्तन्वाराः अबद्धं पुरुषं वशं त्वं यज्ञं बहिर्ष प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अजयन्त साध्या वृजयच्छये तस्माद् यज्ञः सर्ववृतः रजस्सामानि जज्जरे छन्दागुंसे जज्जरे तस्माद् यजुस्तस्मादजायत यत्पुरुषं पिबयः अतिदाभ्यकल्पयन् मुखं किमस्य गौ बाहु बाहोरोबाधाविच्छेदे ब्राह्मणोऽश्वमदवासीत् बाहोराजन्यकृतः पूरोदर्शयद्वैश्यः पथ्यागुं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत मुखादन्द्रष्टाग्निष्ट प्राणद्वायोरजायत आज्ञादासीदन्तरिक्षं श्रीराज विद्यते। तं राजाधिराजाय प्रसङ्गसायने नमो वयं वै श्रवणाय गोर्महे समेत्कामान् कामकामानमत्यं कामे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। तदङ्घेन श्रीमन्महादेवाय नमः। अतः सुवर्णपुष्पाणि समर्पयामि। अतः मङ्गल नीराधनं दर्शयामि। नमः श्रीधनहस्तमेवासनाय वासुदेवसे श्रीहस्तगिरिनाथाय देवराजाय मङ्गलम् कमलाकसकस्तूरी गच्छनान्तिरोच्यते यादवान्द्रनिवासाय सम्पत्पुत्राय मङ्गलम् नीलाचलनिवासाय नित्याय परमात्मने सुभद्राप्राणाधाय श्रीजगन्नाथाय मङ्गलम् मङ्गलाशासर्वदेवताचार्य पुरोगमे सर्वेश्वपूर्वैराजेश्वराय त्रयम्बकाय त्रिपुरान्तकाराय त्रिकालाग्निकालाय कालाग्नि रुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सततं विश्वतः परमां नित्यं विश्वं नारायणगुं हरिं विश्वतो भवदेवते पदिं विश्वष्टाग्नेश्वरगुं कविगं समुद्रेन्दं विश्वसम्भवं पद्मघोषं प्रतीकाशं हृदयञ्चाबुधोमुखम् ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् महादेवै च विद्महे विष्णु यानि गाने च पापानि च जन्मार्तानि च दाने दानेऽहं पापं प्रेक्षं पदे पदे पापोऽहं पापकर्माणं पापात्मा पापसम्भवाय मां प्रिया देव शरणागतवत्सल अन्यदं शरणं नास्ति तमेवानं शरणं मम तस्मात् कृष्णाय परमस्सु सर्वे जनाः सुखिनो भवन्तु। ॐ शान्तिः शान्तिः शान्तिः। तदन्येन श्रीमन्महादेवाय नमः। अतः लोकैकदीपाङ्करां श्रीमन्मन्दकटाक्षरश्रीविभव ब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यसुरञ्जनीं दर्शयामि। वन्दे मुकुन्दप्रियां हिरण्यवरणां हरणीं सुवर्णतसुप्रदां चित्रां कन्वयीं लक्ष्मीं रामश्वं पुरुषारहम् अश्वपूर्वामदमध्यामस्ति नाथप्रबोधिनीं श्रियं देवीर्भक्तये श्रीमा देवीर्जुनां तां सोऽस्मितां हिरण्यप्राकारामारुद्रां जलन्तीं तृप्तां नर्तयन्ति पद्मेशिनां पद्मवर्णां त्वाहि भो भक्त्वये श्रियं मनसः अस्मितां हिरण्यप्राकारामार्द्रां जलन्तीं तृप्तां दर्पयन्तीं पद्मेशिनां पद्मवर्णां त्वाहि मो भक्त्वये महिश्रीश्रेदां यशः गर्भमेव प्रजाभूता महि सम्भवगर्भमा स्वयं वासय मे कुले मातरं पद्ममालिनी पापस्सुगन्धदिग्धानि जिह्वे गृहे देवी मातरं स्वयं वासय मे कुले आरुद्धां पुष्करणीं पुष्टिं सुवर्णां हेममाक्ष्मीमनवगामिनीं यस्यां हिरण्यं विन्ध्येयं गामश्वं पुरुषानहम् अश्वपूर्वामृतः विद्याय नमः सर्वभूताहितप्रदाय नमः श्रुतये नमः विमुक्तवे नमः सरवे नमः परमात्मिकाय नमः वाचन् नमः पद्मानलाय नमः पद्मने नमः पुण्यग्रन्थाय नमः सुप्रसन्नाय नमः प्रसादमकवे नमः चन्द्रवदनाय नमः चन्द्रसमोदरं नमः चर्भुजाय नमः इन्दिराय नमः इन्दुशीतलाय नमः महल्लाय नमः वृष्टिये नमः शिवाय नमः शिवकारिणे नमः विमलाय नमः विश्वजनन्ये नमः दारिद्र्यपालकदेवताभ्यो नमः चण्डापचण्डादिव्यया विजयदेवताभ्यो नमः श्रीसिंहद्वारदेवताभ्यो नमः साक्षात् लक्ष्मीस्वरूपिणीं श्रीमन्मः देवाय नमः नानाविधानपरिमलपत्र पुष्पाञ्जलिं समर्पयामि नानाविधानि परिमलपत्र पुष्पाञ्जलिं समर्पयामि। यतः। श्रीमन्महादेवाय नमः। अतः नारिकेलापणं निवेदयामि। ध्रुवन्ते राजा वरुणा ध्रुवन्द्रो बृहस्पतिः ध्रुवन्द्रिन्द्रश्चाग्निश्च राष्ट्रङ्गायनां ध्रुवं मुहूर्तकालयनामूल्यादीनां नवानां ग्रहाणामत्यन्त आनुकूल्यताफलसिद्धिरस्तु। तदेव लग्नं सुधनं तदेव धाराफलं चित्रफलं तदेव विद्याफलं दैवफलं तदेव लक्ष्मीपदे कैङ्कर्यस्वरामै यत्र योगीश्वरकृष्णो तत्र धनुर्धरा तत्र विजयो भूति ध्रुवाणि मम सकलकल्याणभाञ्जयुक्तानां यादेवो नाम रूपाणं या देवी सर्वमङ्गला संस्मृतो पूज्यो सर्वतो भूति ध्रुवाणि। मुहूर्तकाले सूर्यादीनां मुहूर्तकालेन सूर्यादीनां आनुकूल्यताफलसिद्धिरस्तु। तदेव రండి అందరూ మా సెంటర్ లోపలికి ఎంటర్ అవ్వండి. ముహూర్తకాలేన సూర్యాదీనాం నవానాం గ్రహాణాం అత్యంత ఆనుకూల్యతాఫలసిద్ధిరస్తు. లేదు బాబాయ్ బాబాయ్ Let's go.